जङ्गप्रयातं चतुर्भिर्यकारैः भुजङ्गप्रयातं चतुर्भिर्यकारैः नमामीशमीशान निर्वाणरूपं विभुं व्यापकं ब्रह्मवेदस्वरूपं निजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशवासं भजेऽहम् नमस् तेस्तु गंगे गङ्गे त्वदङ्गप्रसङ्गात् भुजङ्गास्तुरङ्गा कुरङ्गाः प्लवङ्गाः अनङ्गारिसङ्गा सभङ्गा शिवाङ्गा भुजङ्गाधिपाङ्गी कृताङ्गा भवन्ति नयाचे याचे गजालीम् न वा बाजिराजिं चित्तं मदीयम् कदाचित् इयं सुस्तनीमस्तकन्यस्तकुम्भा कुरङ्गी लवङ्गी दृगङ्गीकरोतु द्रुतविलम्बितमाह नभौ भरौ ननननानन नाननना शशिदिवाकरयोर्ग्रहपीडनम् द्रुतविलम्बितमाह नभौ भरौ शशिदिवाकरयोर्ग्रहपीडनं गजभुजङ्गमयोरपि बन्धनं मतिमतां च विलोक्य दरिद्रतां विधिरहो बलवानिति मे मतिः श्रुतिसुखभ्रमरस्वनगीतयः कुसुम कोमल दन्तरुचो बभूः उपवनान्तलता पवनाहतैः किसलयै सलयैरिव पाणिभिः पितुरनन्तरमोत्तर कोसलान् समधिगम्य समाधिजितेन्द्रियः दशरथः प्रशशास समेदिनीम् यमवतामवतां च धुरी स्थितः नव पलाश, पलाश पुरः स्फुटपराग परागतपङ्कजम् मृदु लतान्त ससुरभिं सुरभिं सुमनोभरैः मधुरयं मधुरैरपि कोकिला कलरवैर्मलयस्य च वायुभिः विरहिणः प्रणिहन्ति शरीरिणो विपदि हन्त सुधापि विशायते धुत कदम्बकदम्बक परागम मन्थरा हृत तुषार तुषारति

शैवले नापि रम्यं मलिनमपि हिमांशोर्लक्ष्मलक्ष्मीं तनोति इयमधिकमनोज्ञा वल्कलेनापि तन्वी किमिव हि मधुराणां मण्डनं नाकृतीनाम् अरुणजलजराजी जल बहलमधुपमाला कज्जलेन्दीवराक्षी बहल मधुपमाला अनुपतति विरावैः पत्रिणा व्याहरन्ति रजनीमचिरजाता पूर्वसंध्यासुतेव मनसि वचसि पुण्यपीयूष पूर्णा त्रिभुवनमुपकार श्रेणिभिः प्रीणयन्तः परगुण परमाणून् पर्वतीकृत्य नित्यम् निज विकसन्तः सन्ति सन्तः कियन्तः करचरणकृतं काय वा कायजं कर्मजं वा श्रवणनयनजं मान वा मानसं वा पराधम् विहितमभिहितं वा सर्वमे तत्क्षमस्व जय जय करुणाभे श्रीमहादेव शम्भो असित स्यात् कज्जलम् सिन्धु पात्रे लेखनी पत्रमूर्वी लिखति यदि गृहीत्वा शारदा सर्वकालम् तदपि तव गुणानाम् ईशपारं न याति पवन च स्थूलधाराशरौघ स्तनितपटः नादः स्पष्टवीद्युत्पताकः हरति कर खशाङ्कस्य मेघो नृप इव पुर मन्दवीर्यस्य शत्रो गुणवद गुणवद् वा कुर्वता कार्यमादौ परिणतिरवधार्या यत्नतः पण्डितेन अतिरभसकृतानाम् कर्मणामा विपत्तेर्भवति हृदय दाही शल्यतुल्यो विपाकः नाना नन नान मन्दा क्रान्ताम्बुधिरसनगैर्मोभनौ तौ गयुग्मम् कश्चित् कान्ता विरहगुरुणा स्वाधिकारात्प्रमत्तः शापे नास्तं गमितमहिमा वर्षभोगेण भर्तुः यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छाया तरुषु वसतिं रामगिरियाश्रमेषु धूमज्योतिः सलिलमरुतां सन्निपातः क्व मेघः सन्देशार्थाः क्व पटुकरणैः प्राणिभिः प्रापणीया इत्यौत्सुक्यादपरिगणयन् गुह्य कस्तं ययाचे कामार्ता हि प्रकृति कृपणाश्चेतना चेतनेषु पश्चात्पुच्छम् वहति विपुलम् तच्च धूनो त्यजस्रम् दीर्घग्रीवः स भवति खुरास्तस्य चत्वार एव शष्पाण्यत्ति प्रकिरति सकृत् पिण्डका नाम्रमात्रान् किं व्याख्यानैर्व्रजति स पुनर्दूर मेह्येहि यामः नन्वात्मानम् बहु विगणयन् आत्मनैवावलम्बे तत्कल्याणि त्वमपि नितरां मा गमः कातरत्वं कस्यात्यन्तं सुखमुपनतं दुःखमेकान्ततो वा नीचैर्गच्छत्युपरि च दशा चक्रने